हरि ओम दशकम 89 रमा जाने जाने यदि हतव भक्तेषु विभवो न सद्य संपद्यः तदिह मद कृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युति कथा सद्यः प्रसादरुषितान् विधिशङ्करादीन् केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमधीर्घदृष्ट्या स्पष्टं मृकासुरा उदाहरणं कलास्मिन् शकुनिजस्स तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु तपस्तप्त्वाद्घोरं स खलु कुपितः सप्तमदिने शिरश्चित्वा सद्यः पुरहरमुपस्ताप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन विधनं जगन्नातद्वव्रे भवति विमुखानां क्व शुभधीः मुक्तारम्भन्तु मुक्तो हरिणपतिरिव प्राद्रवत्सोऽथ रुद्रं दैत्याद्भीत्या स्म देवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरुक्ष्यन्तम् उद्वीक्ष सर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुष तस्थिषेद्दानवाय भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाच सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यम् अङ्गुलीम् अङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती विकटवासिनः तापसाः त्रिमूर्तिषु समादिशन् अधिकसत्त्वान्तवेदितुम् अयं पुनः अनादारदुदित रुद्धरोषे विधौ हरेऽपि चज्जिहंसिषौ गिरिजया धृते त्वामगात् सुप्तं रमाङ्कभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोथितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादिः निश्चित्यते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेवम् अच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजेमः जगत्सृष्ट्याधौ त्वां निगमविनिहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमपरसनिर्द्वैतवपुषं परात्मनं भूमन् पशुपवनिता भाग्यनिवहं परीतापश्रान्त्यै पवनपुरवासिन् परिभजे परितापश्रान्त्यै पवनपुरवासिन् परिभजे नारायणाखिलगुरो भगवन्नमस्ते।